अथ श्रीकेतुस्तोत्रम्। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद केतुग्रहपीडितानाम् ब्रह्मणा कीर्तितम् पुरा। एकः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थोऽपि विदाहकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोस्तमस्तथा नवमः पापकण्ठश्च दशमो नरपीडकः एकादशस्तु श्रीकण्ठो वनमाला विभूषणः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पीड्येते सर्वकालेषु दिवाकरनिशाकरौ कलशे नीलवर्णाभे प्रभाकरनिशाकरौ निक्षिप्ययेतु षट्कोणे पद्मे चाष्टदले क्रमात् केतुम् कराळवदनम् सर्वलोकभयङ्करम् प्रतिमाम् वस्त्रसंयुक्ताम् चित्राम् चैव प्रदापयेत् दानेनानेन सुप्रीतो भवेयुः सुखदायिनः वत्सरम् प्रयता भूत्वा पूजयन्ति नरोत्तमाः मूलमष्टोत्तरशतम् ये जपन्ति नरोत्तमाः तेषाम् केतुप्रसादेन न कदाचिद्भयम् भवेत्। इति श्रीब्रह्माण्डपुराणे वामदेवसंवादे श्रीकेतुस्तोत्रम्।